गौरीशं देवं मृत्युञ्जयेश्वरं मृतसञ्जीवनं नाम्ना कवचं प्रजपेत् सदा। सारासारतरं पुण्यं गुह्याद्गुह्यतरं शुभं महादेवस्य कवचं मृतसञ्जीवनामकम्। समाहितमना भूत्वा शृणुष्व कवचं शुभम् श्रुत्वैतद्दिव्यकवचं रहस्यं कुरु सर्वदा। वराभयकरो यज्वा सर्वदेवनिषेवितः मृत्युञ्जयो महादेव प्राच्यां मां पातु सर्वदा। ददानशक्तिमभयां त्रिमुखं षड्भुजप्रभुः सदाशिवोऽग्निरूपी माम् आग्नेयां पातु सर्वदा। अष्टादशभुजोपेतो दण्डाभयकरो विभुः यमरूपी महादेवो दक्षिणस्यां सदावतु। खड्गाभयकरो धीरो रक्षो गणनिषेवितः रक्षोरूपी महेशो मां नैरत्यां सर्वदावतु। पाशाभय भुज सर्व रत्नाकरनिषेवितः वरुणात्मा महादेव पश्चिमे मां सदावतु। गदाभयकर प्राण नायक सर्वदा गतिः वायव्यां मारुतात्मा मां शङ्कर पातु सर्वदा। शङ्खाभयकरस्थो मां नायक परमेश्वरः यद्भद्रं तन्न आसुव हिरण्यगर्भसमवर्तताग्रे भूतस्य जातः पतिरेक आसीत् सदाधार पृथिवीं व्यामुते मां तस्मै देवाय हविषा विधेम। आत्मदा बलदा यस्य विश्व उपासभिरसितं यस्य देवा यस्य छाया अमृतं यस्य मृत्यु तस्मै देवाय हविषा विधेम। प्राणतो निमिषतो मयि त्वयिकैत्राणो देवाय हविषा विधेम। येन जौरुग्रा पृथिवी चरिरा येन स्वहवितं येन नाकः यो अन्तरिक्षे रजसो विमानः तस्मै देवाय हविषा विधेम। प्रजापते त्वदेतानन्यो विश्वानि जातानि परिता बभूव यत्कामास्ते जुहुमस्तन्नो अस्तु वयं श्यामपतयो रयीणां स नो बन्धुजनिता सविधाता धामानि वेदभुवनानि विश्वा यत्र देवाय अमृतमान
अग्नेनय सुपताराये अस्मान् विश्वानि देवयुनानि विद्वान् युयोग्य संयुजुरणमेनो भूयिष्ठान्ते नम वित्तिं विधेम। ईश्वर स्तुति प्रार्थना उपासना प्रकरणम्। सर्वात्मान्तरदिग्भागे पातु मां शङ्कर प्रभुः। शूलाभयकर सर्व विद्यानामधिनायकः ईशानात्मा तथैशान्यां पातु मां परमेश्वरः। ऊर्ध्वभागे ब्रह्मरूपी विश्वात्मा सदावतु शिरो मे शङ्करः पातु ललाटं चन्द्रशेखरः। मध्यं सर्वलोकेशस्त्रिनेत्रो लोचनेवतु भ्रूयुग्मं गिरिशः पातु कर्णौ पातु महेश्वरः। नासिकां मे महादेव ओष्ठौ पातु वृषध्वजः। जिह्वां मे दक्षिणामूर्तिर्दन्तान् मे गिरिशोऽवतु। मृत्युञ्जयो मुखं पातु कण्ठं मे नागभूषणः। पिनाकी मत्करौ पातु त्रिशूली हृदयं मम। पञ्चवक्त्रस्तनौ पातु उदरं जगदीश्वरः। नाभिं पातु विरूपाक्ष पार्श्वौ मे पार्वतीपतिः। कटद्वयं गिरीशो मे पृष्ठं मे प्रमदाधिपः। गुह्यं महेश्वरः पातु ममोरु पातु भैरवः। जानुनी मे जगद्धर्ता जङ्गे मे जगदम्बिका। पादौ मे सततं पातु लोकवन्द्यः सदाशिवः। गिरिशः पातु मे भार्यां भवः पातु सुतान् मम। मृत्युञ्जयो ममायुष्यं चित्तं मे जगदीश हरे। जनों के संकट जनों के संकट चला। जय जगदीश हरे। जय दुख बिन से मन का कर आवे। कष्ट मिटे तन का ओम जय जगदीश हरे। जो जावे फल पावे दुख बिन से मन का स्वामी। दुख बिन से मन का सुख संपत्ति घर आवे। सुख संपत्ति घर आवे। कष्ट मिटे तन का ओम जय जगदीश हरे। ओम जय जगदीश हरे। गणनायकः सर्वाङ्गं मे सदा पातु कालकालः सदा शिवः। एतत्ते कवचं पुण्यम्
देवतानां च दुर्लभम् कृतसञ्जीवनं नाम्ना महादेवेन कीर्तितम् सहस्रावर्तनं चास्य पुरश्चरणमीरितम् यः पठेत् शृणुयात् नित्यम् मोहि सुमति ॐ जय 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 सुमनाजी नारायण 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 ओम सत्यनारायण नारायण ओम सत्यनारायण नारायण ओम जय जगदीश नारायण नारायण ओम नारायण नारायण ओम नारायण नारायण ओम ओम जय शांति सर्वं शांति शांतिरेव शांति सामा शांतिरेधि ओम शांति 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 कीजिए प्रभु त्रिभुवन में जल में तल में और गगन में अंतरिक्ष में अग्नि पवन में औषधि वनस्पति वन उपवन में सकल विश्व में जड़ चेतन शांति कीजिए प्रभु त्रिभुवन में के उपदेश वचन में क्षत्रिय के द्वारा हो रण में वैश्वजनों और शूद्र के हो शांति कीजिए प्रभु त्रिभुवन में निर्माण सृजन में नगर ग्राम में और भवन में जीव मात्र के तन में मन में हो कण कण में शांति कीजिए प्रभु त्रिभुवन में कीजिए प्रभु त्रिभुवन में ओम शांति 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 ही सर्वे जना सुखिनो भवन्तु लोका समस्ता सुखिनो भवन्तु शोभितलिङ्गं जन्मदुःखविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् तत्प्रणमामि सदा शिवलिङ्गम् प्रणमामि सदा शिवलिङ्गम् कनक महामणिवेष्टितलिङ्गं फणिपतिवेष्टितलिङ्गं विघ्नविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् पङ्कजहारसुशोभितलिङ्गं सञ्चितपापविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् देवगणाश्रितसेवितलिङ्गं भावै भक्ति भक्तिवचलिङ्गं दिनकरकोटिप्रभाकरलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् सर्वसमुद्भवकारणलिङ्गम् अष्टदलिङ्गं प्रणमामि सदा शिवलिङ्गं प्रणमामि सदा सुरवरपूजितलिङ्गं सुरवनपुष्पराचितलिङ्गं परम परम परमात्मक
तत्प्रणमामि पुण्यं पठेत् शिवसन्निधौ लोकमवाप्नोति शिवेन सह मोदते। नमः शिवाय। ॐ नमः शिवाय। ॐ नमः शिवाय। श्रावयेत्सु समाहितः सकालमृत्युं निर्जित्य सदायुष्यं समश्नुते। हस्तेन वा यदा स्पृष्ट्वा मृतं सञ्जीवयत्यसौ आधयो व्याधयस्तस्य न भवन्ति कदाचन। कालमृत्युम् अपि प्राप्तम् असौ जयति सर्वदा। अणिमादिगुणैश्वर्यम् लभते मानवोत्तमः। युद्धारम्भे पठेद्वेदम् अष्टाविंशतिकारकम्। युद्धमध्ये स्थितः शत्रु सद्यः सर्वैर्न दृश्यते। ब्रह्मादीनि चास्त्राणि क्षयं कुर्वन्ति तस्य वै विजयं लभते देव युद्धमध्येऽपि सर्वदा। प्रातरुत्थाय सततम् यः पठेत् कवचं शुभम् अक्षय्यं लभते सौख्यम् इह लोके परत्र च। सर्वव्याधि विनिर्मुक्तः सर्वरोगविवर्जितः अजरामरणो भूत्वा सदा षोडशवार्षिकः। विचरत्यखिलान् लोकान् प्राप्य भोगांश्च दुर्लभान्। तस्मादिदं महागोप्यं कवचम्